ಕೇಳಿರಣ್ಣೋ ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ, ಕೇಳಿರಣ್ಣೋ ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ. ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್, ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್. ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್, ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್. SRK ಲ್ಯಾಡರ್ಸ್, ಮುಕ್ರಂಪಾಡಿ, ಪುತ್ತೂರು, ದಕ್ಷಿಣ ಕನ್ನಡ.
ಪ್ರಾಣಿ ಕೊಂಬುದು ಯಾರು ಇಲ್ಲಿ ನಾವು ಫಸ್ಟ್ 1,26,000 ಜನ ಹೋಗ್ತೀರಿ सरस्वती जतागन्तु यज्ञम् हवन् देवे जुजुषाणा घृता चेशग्मान्नो वाचमुषते शृणोतु श्रीसरस्वत्यै नमः। ॐ नमो भगवते रुद्राय। हरिः ॐ नमस्ते रुद्रमन्यवतुतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। प्रात इषः शिवतमा शिवं बभूवते धनुः
शिवाशरव्यायातवतया नो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तजानस्तनुवाशन्तमया गिरिशन्ताभिचाकशी यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु मारिकुं पुरुषं जगत् शिवेन वचसा गिरिशाच्चावदामसि यथा नः सर्वविद्यगजयक्ष्मगुं सुमना असत् अद्य वोचदति वक्ता प्रथमो दैव्योऽभिषग् अहेगश्च सर्वाञ्जम्भयन् सर्वाश्च धान्यः असौ यः साम्रो अरुणोदतबप्लुः सुमङ्गलः ये ते मागुं रुद्रा अभितो दिक्षुश्रिताराः सहस्रनो वैशाखुम्भेण ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वा भूतानि सदृष्टो मृडयानिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे अतो मे अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोऽभ्याम् याश्चते हस्त इषवः पराता भगवो वपा अवतर्क्य धनुस्त्वं सहस्राक्षते सुते विशीर्षसन्ध्यानां मथा शिवो नः सुमना भव विद्यन्तनुप्रपर्दिनो विशल्यो बाणवागुंसुता अनेकन्नस्तेशव आधुरस्य निषङ्गतिः याते वेतिर्मे दुष्टमहस्ये प्रभोमते धनुः तयात्माय विश्वतत्त्वमयक्ष्मया परिमुदा नमस्ते अस्त्वायुधायानाथकाय कृष्णवे शुभामुदते नमो बाहुभ्यां तव तन्मये परिते तन्मनो भेदिरस्मान् प्रणतुरीश्वरः अथो य इषुभिस्तवारे अस्मिन् निदेहितं कम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनाङ्गे दिशान्त्यपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमः सस्मिञ्जराय त्रिशीमते पतीनां पतये नमो नमो वक्तुशालविद्याविनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य जगतां पतये नमो नमो रुद्राय तथाभिने प्रेमणां पतये नमो नमः स्तुताय यवनानां पतये नमो नमो लोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो सुवन्तये वायुवस्त्रायूषधीनां पतये नमो नमः घोषाय गङ्गयते पत्नीनां पतये नमो नमः कृष्णगीताय धावते सत्त्वनां पतये नमः नमस्रहमानाय दिव्याभिराव्याभिनीनां पतये नमो नमः नमस्ताय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुभिमते तस्कराणां पतये नमो नमो पञ्चते परिपुञ्चते परायुमनां पतये नमो नमो निषेवते परिसरायारण्यानां पतये नमो नमः काव्यज्योतिकागुं सद्यो मुष्णां पतये नमो नमो सिमभ्यो नक्तञ्चरभ्यः प्रकन्दानां पतये नमो नमः उष्णेषिणे गिरिचराय कुरुञ्चानां पतये नमो नमः शुमभ्यो दन्वारेभ्यश्च वो नमो नमः आतन्वारेभ्यः प्रतिदारेभ्यश्च वो नमो नमः आयच्छद्भ्यो विदुषद्भ्यश्च वो नमो नमोऽस्यद्भ्यो
आदित्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वयोजाग्रभ्यश्च वो नमो नमः तिष्ठद्योजाग्रभ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यश्च वो नमो नमः कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्गहेतभ्यश्च वो नमो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च चितिकण्ठाय च नमः प्रपद्धिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिखिविष्टाय च नमो गिरिष्टमाय केशमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चादिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्ध्याय च संज्ञाय च नमः सुरोस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः पूर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो मन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरताय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिन्दिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दव्याय च हनन्याय च नमो कृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्मृत्याय च पत्याय च नमः कार्याय च दीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाद्याय च तमेशन्द्राय च नमः कोऽप्याय च भट्याय च नमो वर्षाय च वर्षाय च नमो वेक्याय च विद्युक्ताय च नमः ईन्द्रियाय च तप्याय च नमो वाक्याय च रेष्म्याय च नमो वासुभ्याय च वासुभाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवराय च नमः कीर्त्याय च पूज्याय च नमः भार्याय च भार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः शक्याय च गेण्याय च नमः स्थित्याय च प्रवाक्याय च नमः इण्याय च प्रपत्याय च नमः विमुञ्चिषाय च क्षयणाय च नमः प्रपर्दिने च पुलस्त्रये च नमो गोष्ठ्याय च कृष्याय च नमः स्तव्याय च गेक्षाय च नमः आचार्याय च वरेष्ठाय च नमो ददव्याय च निमेष्याय च नमः पापुंसव्याय च रजस्याय च नमः अश्युष्याय च हरिष्याय च नमो गोप्याय च लप्याय च नमः ऊर्व्याय च सोम्याय च नमः
पुण्याय च पर्णशब्दाय च नमो प्रमाणाय च विघ्नते च नम आक्षिरते च प्रक्षिरते च नमो भक्तिरिकेभ्यो देवानागुंहृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वक्तेभ्यो नम आनिर्हतेभ्यो नम आमीवक्तेभ्यः ग्रापे अन्धतस्पते दरिद्रं नीलोजा येषां पुरुषाणां येषां पशूनां भेर्मा रोमो येषां किञ्चनामत् शाते शिवा तनो शिवा विश्वामेधि शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमां रुद्राय तपसे कपर्दिने क्षयद्रि ಕಾರ್ತಿಕ್ ನಾನು ಮರ ಕಟ್ಟಿನ ಕೇಳಿರಣ್ಣು ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ ಕೇಳಿರಣ್ಣೋ ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್. SRK ಲ್ಯಾಡರ್ಸ್, ಮುಕ್ರಂಪಾಡಿ, ಪುತ್ತೂರು, ದಕ್ಷಿಣ ಕನ್ನಡ. प्रचरन्ति शकावन्तो निषङ्गिणः एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे सहस्रयोजने वदन्मानि तन्मभि नमो रुद्रेभ्यो ये पृथिव्यान्येऽन्तरिक्षे ये दिविगेषामन्नं वातो वर्षमिषवस्तेभ्यो प्राचेर्दश दक्षिणा दश प्रतीचेर्दशो देचेर्दशोत्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं नो यश्च नो त्वेष्टितं भोजम्भे ददामि ॐ शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे पस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वश्च मे महश्च मे संविच्च मे ज्ञानञ्च मे सोश्च मे पशोश्च मे श्रीरञ्च मे दयश्च मृतञ्च मे पृतञ्च मे लक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ॐ शान्ति शान्ति शान्तिः हर नमः पार्वतीपतये हर हर महादेव.
ಕೇಳಿರಣ್ಣು ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ ಕೇಳಿರಣ್ಣೋ ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ SRK ಲ್ಯಾಡರ್ಸ್ ಮುಕ್ರಂಪಾಡಿ ಪುತ್ತೂರು ದಕ್ಷಿಣ ಕನ್ನಡ.
ಜನರಿಗೆ ವಿನಂತಿ, ಈ ಬಂದಿರದ ಸುಮಾರು 4 ವರ್ಷ ಹೆಣ್ಣಮಜ್ಜರು ಚಿರತೆಯನ್ನ ಕುಟುಂಬದಲ್ಲಿ ದೇವಸ್ಥಾನಕ್ಕೆ ಅರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ವರ್ಷ ಪ್ರತಿ ಒಂದು ಸುತ್ತು ಈ ಬಂಡಿರಥನು ಮೈಸೂರು ದೇವರನ್ನ ಸೇವೆ ಮಾಡ್ತಾರೆ. ಆಂಡ ಇತ್ತೆ ಜನಕಲೆ ಟೈಪಿನ ಭಾವನೆ ಉಂಟಂತ ಅವು ಚಿರತೆಯನ್ನ ಬಂಡಿರಥ ಆ ಭಾವನೆ ಉಂಟು. ಅವು ಸದಾಶಿವಾಗ ಅರ್ಪಣೆ ಆಯ್ನಿರ್ತಾರೆ. ನಮ್ಮ ದೇವಸ್ಥಾನಗಳಲ್ಲ ಇತ್ತೆ ಹೆಚ್ಚಿನ ಸಮಸ್ಯೆ ಬಂದ ಇನ್ನು ಮಲ್ಲರಥರು ಹೋಯ್ತಿಲಕ ಮಾತೇರು ಹೋಯ್ತಾರ ಮೂಳು ಜಾಗೆದ ಒಂದು ಇಕ್ಕಟ್ಟು ಉಂಟು ಹೇಳ್ತಾತು ಏರೆಗೆ ಭಾರಿ ಒಂದು ಆಸೆ ಉಂಟು. ಅಕ್ಲೆ ಅಂಗಿದೆತ್ತದು ಹೋಯ್ತಾರ ದೇವಂತದ ಮಾತೇರ್ಲು ಬರ್ತದೆ. ಇದು ದೇವಸ್ಥಾನ ದಿನ ಅಂಚಲ ಆಸೆ ಉಂಟು ಅಂಗಿದೆತ್ತದ ಇದು ಗೊತ್ತಿದೆ. ಏನಿದೆ ಪುಗವ
ಸದಾಶಿವ ದೇವರ ಪಾತ್ರವಿಂದಕ್ಕೆ ಗೋವಿಂದಾರಿ
ಕೇಳಿರಣ್ಣು ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ ಕೇಳಿರಣ್ಣೋ ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್. SRK ಲ್ಯಾಡರ್ಸ್, ಮುಕ್ರಂಪಾಡಿ, ಪುತ್ತೂರು, ದಕ್ಷಿಣ ಕನ್ನಡ.
ಬೇಗ ಬದಲಿಗೆ ಬಾಕಿಂದ ಬೇಗ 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 ಅಲ್ಪ ಬಂದು ಮಾಡ್ಕೊಳ್ಳೆ ಸ್ವಲ್ಪ ಬಂದು ಮಾಡ್ಕೊಳ್ಳೆ ನಾನು ಎಂಜಾಯ್ ಟೀಚಿ ಬಿಡೋಷ್ಟೇ ಕೊಡೆಯವ್ರಿ ಕೊಡೆಯವರು ಒಂದು ಮಾಡ್ಕೊಳ್ಳೆ
ಶಿವಣ್ಣ ತಗೊಂಡವ್ರು ಮತ್ತೆ ಇಷ್ಟಗಳು ಅಗತ್ಯ ಇಲ್ಲ. രണ്ട് സർക്കിത്തെ തുണിയറി ഒരോണೆ ಅಲ್ಪ ಏರಿಯಾಗೆ ಇದೊಂದು ಜರ ಮಾತ್ರ ಅಂಜನ ಮಾತ್ರ ಅಂಜನ ಹಂಗೆ ಬಾಕಿ ಕೇಳ್ದ ಅಂಜನ ಮಾತ್ರ ಆಯ್ತಲ್ಲ ಯಾರು ಬಾಕಿ ಇಲ್ಲ ಅಂಜನ ಕೇಳಿರಣ್ಣು ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ ಕೇಳಿರಣ್ಣೋ ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ
ಬಂಧುಗಳೇ, ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್. ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್. ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್. ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್. SRK ಲ್ಯಾಡರ್ಸ್, ಮುಕ್ರಂಪಾಡಿ, ಪುತ್ತೂರು, ದಕ್ಷಿಣ ಕನ್ನಡ.
ಕೇಳಿರಣ್ಣು ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ ಕೇಳಿರಣ್ಣೋ ಕೇಳಿರಕ್ಕೋ ರೈತ ಬಾಂಧವರೇ ರೈತ ಬಂಧುಗಳೇ ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಕರ ಮಿತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ ಕೃಷಿಗೊಂದು ಸೂತ್ರ ನಮ್ಮ SRK ಲ್ಯಾಡರ್ SRK ಲ್ಯಾಡರ್ಸ್ ಮುಕ್ರಂಪಾಡಿ ಪುತ್ತೂರು ದಕ್ಷಿಣ ಕನ್ನಡ.